ओम श्री परमात्मने नमः। अथ त्रिशोथियोऽध्यायः। अथातः त्रिशोथीयम् अध्यायं व्याख्यास्यामः। इति ह स्माह भगवान् आत्रेयः। त्रयः शोथा भवन्ति, वातपित्तश्लेष्मनिमित्ताः। ते पुनः द्विविधा निजागन्तुभेदेन तत्रागन्तवः छेदनभेदनक्षणनभञ्जनपिच्छनोत्पेषणप्रहारवदबन्धनाः वेष्टनव्यदनपीडनादिभिः वा भल्लातकपुष्पफलरसात्मगुप्ताशूककृमिशूकाहितपत्रलतापुष्पकमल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 पत्रलतापुष्पक
गुल्म संस्पर्शनैः वा स्वेदन परिसर्पणाव मूत्रणैर्वा विषीणां सविष प्राणी दंष्ट्रा दन्तविषाण नखनिपातैर्वा सागर विष वात हिम दहन संस्पर्शनैः वा शोथाः समुपजायन्ते। ते पुनः यथास्वं हेतु व्यञ्जनैः आदौ उपलभ्यन्ते निज व्यञ्जनैक देश विपरीतैः बंधन मंत्रा गद प्रलेप प्रताप निर्वापणादिभिः च उपक्रमैः उपक्रम्यमाणाः प्रशान्तिम् आपद्यन्ते। निजः पुनः स्नेह स्वेद वमन विरेचन आस्थापन अनुवासन शिरो विरेचन अनाम यथावत् प्रयोगान् मिथ्या संसर्जनाद्वा छर्द्य लसक विसूचिका श्वास कासातिसार शोष पाण्डुरोगोदर ज्वर प्रदर भगन्धरार्षो विकारातिकर्षणैः वा कुष्ठ कण्डु पीडकादिभिर्वा छर्दि क्षवथूद्गार शुक्र वात मूत्र पुरिष वेगधारणैः वा कर्म रोगोपवासाद्वकर्षितस्य वा सहसा अति गुर्वं ललवण पिष्टान्न फल शाक राग दधि हरितक मद्य मंदक विरूढ नव शूक समी धान्यानुपोदक पिशितोपयोगान् मृत् पंक लोष्ट भक्षणान् लवणाति भक्षणात् गर्भ संपीडनात् आम गर्भ प्रपतनात् प्रजातानां च मिथ्योपचारात् उदीर्ण दोषत्वाच्च शोफाः प्रादुर्भवन्ति। इत्युक्तः सामान्यो हेतुः अयं तु अत्र विशेषः। शीत रुक्ष लघु विशद श्रमोपवासातिकर्षण क्षपणादिभिः वायुः प्रकुपितः त्वं मांस शोणितादीनि अभिभूय शोफं जनयति। स क्षिप्रोत्थान प्रशमो भवति तथा श्यामारुणवर्णः प्रकृतिवर्णो वा चलः स्पन्दनः हर परुष भिन्नत्वग्रोम छिद्यत इव भिद्यत इव पिड्यत इव सूचीभिरिव तुद्यते पिपीलिकाभिरिव संसृप्यते शर्षपकल्कावलिप्त इव चिमिचिमायते संकुच्यत आयम्यत इवेति वातशोथः। उष्ण तीक्ष्ण कटुक क्षार लवणाम्लाधीर्ण भोजनैरज्ञात पप्रतापैश्च पित्तं प्रकुपितं त्वं मांस शोणितान्यभिभूय शोथं जनयति।
स क्षिप्रोत्थान प्रशमो भवति कृष्ण पीत नील ताम्राव भास उष्णो मृदुः कपिल ताम्र रोमा उष्यते दूयते धूप्यते ऊष्मायते स्विद्यते क्लिद्यते न च स्पर्शम उष्णम च शुषूयत इति पित्तशोथः। गुरु मधुर शीत स्निग्धैः अतिस्वप्ना व्यायामादिभिश्च श्लेष्मा प्रकुपितस्त्वं मांस शोणितादीनि अभिभूय शोथं जनयति। सकृच्छ्रोत्थान प्रशमो भवति पाण्डुश्वेतावभासो गुरुः स्निग्धः श्लक्ष्णः स्थिरः स्त्यानः शुक्लाग्ररोमास्पर्शणो सहस्चेति श्लेष्मशोथः। यथा स्वकारणाकृति संसर्गात् द्विजोषजास्त्रयः शोथा भवन्ति यथा स्वकारणाकृति सन्निपातात् सान्निपातिकः एकः एवं सप्तविधो भेदः। प्रकृतिभिः ताभिः ताभिः विद्यमानो द्विविधः त्रिविधः चतुर्विधः सप्तविधः अष्टविधश्च शोथ उपलभ्यते पुनश्चैक एवोत्सेद सामान्यात् भवन्ति चात्र। सूयन्ते यस्य गात्राणि स्वपन्तीव रुजन्ति च पीडितान्युन्नमन्त्यासु वातशोथं तमादिशेत् यश्चाप्यरुणवर्णाभः शोथो नक्तं प्रणश्यति स्नेहोष्णमर्दनाभ्यां च प्रणश्येत् स च सावातिकः। यः पिपासाज्वरार्तस्य दूयतेऽथ विदह्यते स्विद्यति क्लिद्यते गन्धी स पैत्तः स्वयथुः स्मृतः। यः पीतनेत्रवक् त्वक् पूर्वं मद्यात् प्रसूयते तनु त्वक् चातिसारी च पित्तशोथः स उच्यते। सीतः सक्तगतिर्यस्तु कण्डूमान् पाण्डुरेव च निपीडितोऽन्नमति स्वयथु स कफात्मकः। यस्य शस्त्रकुशच्छिन्नात् चोणितं न प्रवर्तते कृच्छ्रेण पिच्छाश्रवति स चापि कफसंभवः। निदानकृत संसर्गात् क्षवयतु साद्विदोषजः सर्वाकृतिः सन्निपातात् चोथो व्यामिश्रहेतुजः। यस्तु पादाभिनिर्वृत्तः शोथः सर्वाङ्गगो भवेत् जन्तो स च सुकष्टः स्यात् प्रसृतः स्त्रीमुखाच्च यः। यश्चापि गुह्य प्रभवः स्त्रिया वा पुरुषस्य वा स च कष्टतमो ज्ञेयो यस्य च स्युरुपद्रवाः। छर्दिः श्वासो रुचिस्तृष्णा ज्वरोति सार एव च सप्तकोऽयं स दुर्बल्यः शोफोपद्रवसङ्ग्रहः। यस्य श्लेष्मा प्रकुपितो जिह्वा मूलेव तिष्ठते आशु सञ्जनयिच्छोथं जायते स्योपजिह्विका। यस्य श्लेष्मा प्रकुपितः काकले व्यवतिष्ठते आशु सञ्जनयिच्छोपं करोति गलशुण्डिकाम्। यस्य श्लेष्मा प्रकुपितो गलबाह्येव तिष्ठते शनैः सञ्जनयिच्छोभं गलगण्डोऽस्य जायते। यस्य श्लेष्मा प्रकुपितस्तिष्ठत्यन्तर्गले स्थिरः आशु सञ्जनयिच्छोभं जायतेऽस्य गलग्रहः। यस्य पित्तं प्रकुपितम् स रक्तं त्वचि सर्पति सोपं सरागं जनयेत् विसर्पस्तस्य जायते। यस्य पित्तं प्रकुपितं त्वचि रक्तं
तेव तिष्ठते सूतं सरागं जनयेत् पिडका तस्य जायते यस्य प्रकुपितं पित्तं शोणितं प्राप्य शुष्यति तिलका पिप्लवो व्यंगा नीलिका तस्य जायते यस्य पित्तं प्रकुपितं शङ्खयोरवतिष्ठते स्वयथु शङ्खको नाम दारुणस्तस्य जायते यस्य पित्तं प्रकुपितं कर्णमूलेव तिष्ठते ज्वरान्ते दुर्जयोन्ताय शोथस्तस्योपजायते वातः प्लीहानम् उद्धूय कुपितो यस्य तिष्ठति शनैः परितुदन् पार्श्वं प्लीहा तस्याभिवर्धते यस्य वायुः प्रकुपितो गुल्मस्थानेव तिष्ठते शोपं ससूलं जनयन् गुल्मस्तस्योपजायते यस्य वायुः प्रकुपितः शोफशूलकरश्चरन् वंशणात् वृषणौ याति वृद्धिस्तस्योपजायते यस्य वातः प्रकुपितस्त्वं मासान्तरम् आश्रितः शोतं सञ्जनयेत् कुक्षा उदरं तस्य जायते यस्य वातः प्रकुपितः कुक्षिमाश्रित्य तिष्ठति नाधो व्रजति नाप्यूर्ध्व मानाहस्तस्य जायते रोगाश्चोत्सेधसामान्य दधिमांसार्बुदादयः विशिष्टानामरूपाभ्यां निर्देश्यासोऽथ सङ्ग्रहे वातपित्तकफायस्य युगपत्कुपितास्त्रयः जिह्वामूलेव तिष्ठन्ते विदहन्तः समुच्छ्रिताः जनयन्ति भृशं शोथं वेदनाश्च पृथग्विधाः तं शीघ्रकारिणं रोगं रोहिणी देवि निर्दिशेत् त्रिरात्रं परमं तस्य जन्तोर्भवति जीवितं कुशलेन त्वनुक्रान्तः क्षिप्रं सम्पद्यते सुखी सन्ति एवं विधा रोगा साध्या दारुणसम्मताः ये हन्युरनुपक्रान्ता मिथ्याचारेण वा पुनः साध्याश्चाप्यपरे सन्ति व्याधयो मृदुसम्मताः यत्नायत्नकृतं येषु कर्मसिद्ध्यत्य संशयम् असाध्याश्चापरे सन्ति व्याधयो याप्यसंनिताः सुसाध्वपि कृतं येषु कर्मयात्राकरं भवेत् सन्ति चाप्यपरे यो रोगा येषु कर्म न सिद्ध्यति अपि यत्नकृतं बालिर्न तान् विद्वान् उपाचरेत् साध्याश्चैवाप्यसाध्याश्च व्याधयो द्विविधा स्मृताः मृदुदारुणभेदेन ते भवन्ति चतुर्विधाः त एव परिसङ्ख्येया विद्यमाना भवन्ति रुजावर्णसमुत्थान स्थानसंस्थाननामभिः व्यवस्थाकरणं तेषां यथा स्थूलेषु सङ्ग्रहः तथा प्रकृतिसामान्यं विकारेषूपदिश्यते विकारनामाकुशलो न जिह्रीयात् कदाचन न हि सर्वविकाराणां नामतोऽस्ति ध्रुवा स्थितिः स एव कुपितो दोषः समुत्थानविशेषतः स्थानान्तरगतश्चैव जनयत्यामयान् बहून् तस्माद्विकारप्रकृति रतिष्ठानान्तराणि च समुत्थानविशेषांश्च बुद्ध्वा कर्म समाचरेत् यो ह्येतत्त्रितयं ज्ञात्वा कर्माण्यारभते भिषक् ज्ञानपूर्वं यथा न्यायं
स कर्म सुनमुह्यति नित्यः प्राणभृतं देहे वातपित्तकफास्त्रयः विक्रेता प्रकृतिस्थाव ताम्बुभुत्सेत पण्डितः उत्साहोच्छ्वास निःश्वास चेष्टा धातुगतिः समा समो मोक्षो गतिमतां वायोः कर्माविकारजं दर्शनं पक्तिरुष्मा च क्षुत्रेष्णा देहमार्दवं प्रभाप्रसादो मेधा च पित्तकर्माविकारजं स्नेहो बन्धः स्थिरत्वं च गौरवं वृषताबलं क्षमाधृतिरलोभश्च कफकर्माविकारजं वाते पित्ते कफे चैव क्षीणे लक्षणमुच्यते कर्मणः प्राकृतद्धानिर्वृद्धिर्वापि विरोधिनां दोषप्रकृतिवैशेष्यं नियतं वृद्धिलक्षणं दोषाणां प्रकृतिर्हानिर्वृद्धिश्चैवं परीक्षते तत्र श्लोकाः संख्यां निमित्तं रूपाणि शोथानां साध्यतां न च तेषां तेषां विकाराणां शोथांस्तांस्तांश्च पूर्वजान् विधिभेदं विकाराणां त्रिविधं बोध्यसङ्ग्रहं प्राकृतं कर्मदोषाणां लक्षणं हानिवृद्धिषु वीतमोहरजोदोष लोभमानमदस्पृहः व्याख्यातवांस्त्रिशोतीये रोगाद्याये पुनर्वसुः इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने त्रिशोतीयो नामाष्टादशोऽध्यायः इति श्री धन्वन्तरिरर्पणमस्तु।